नागेशेन प्रातिपदिकार्थलिंग परिमाणवचन मात्रे प्रथमा इत्यस्मिन् सूत्रे कथं भूतः एतस्मिन् विषये तत्र महान् विचारः अस्माभिः कृतः। किंच लिंगस्य प्रातिपदिकवाच्यत्वम् अस्ति न वा, लिंगं प्रातिपदिकवाच्यमस्ति न वा, एतस्मिन् विषयेपि समोर्नपुंस्कात् तस्माक्षसो नः पुंस् इत्यादि बहूनि प्रमाणानि अस्माभिः तत्र उपन्यस्तानि। तथा च लिंगस्य प्रातिपदिकवाच्यत्वं सुतरां सिद्धं। लिंगस्य प्रातिपदिकवाच्यत्वसिद्धे तत्र लिंगस्य प्रातिपदिकार्थकोक्षिप्रविष्टत्वेन लिंगवैयर्थ्यं सुस्पष्टं। तत्सामर्थ्यादेव तत्र नागेशभट्टः स्वीकरोति प्रातिपदिकार्थं प्रवृत्तिनिमित्ततदाश्रयभूतम्। तत्र केषाञ्चित् विदुषाम् अभिन्नमित्राणाम् अयम् आशयः ह्यः आसीत् यत् प्रवृत्तिनिमित्त आश्रयस्यापि चर्चा संक्षेपेण करणीया आसीत्। यद्यपि लघुशब्देन्दुशेखरस्य मूलग्रन्थे परे तु प्रातिपदिकार्थसूत्रे प्रवृत्तिनिमित्ततदाश्रयभूतः प्रातिपदिकार्थः अङ्गीकर्तव्यः इत्येव उक्तं। किन्नाम प्रवृत्तिनिमित्तं तदाश्रयश्च कः एतस्मिन् विषये चर्चा नागेशेन नैव विहिता लघुशब्देन्दुशेखरस्य मूले ग्रन्थे कथम् अत्यन्तं प्रसिद्धत्वात्। यतो हि प्रवृत्तिनिमित्तं किं भवति तदाश्रयश्च कः एतस्मिन् विषये अन्येषु ग्रन्थेषु तावत् बहुवी चर्चा समागता परिष्काररूपा। अतएव नागेशभट्टेन अत्र विषये अत्यन्तं प्रसिद्धत्वात् एतस्मिन् विषये अत्र चर्चा नैव विहिता। किन्तु प्रवृत्तिनिमित्तस्य सामान्यं यत् स्वरूपं तत्स्वरूपम् अहं भवतां पुरतः उपस्थापयामि। प्रवृत्तिनिमित्तं किं भवतीति प्रथमं तावत् केवलं सामान्यं ज्ञेयं। प्रवृत्तौ जन्निमित्तं तत् प्रवृत्तिनिमित्तं। प्रवृत्तौ व्यवहारः, प्रवृत्तिर्नाम व्यवहारः। यदि कम्बुग्रीवादिमत् पदार्थे घटस्य व्यवहारः, घटशब्दस्य व्यवहारः अस्माभिः क्रियते, घटशब्देन तावत् कम्बुग्रीवादिमत् पदार्थस्माभिः व्यवह्रियते, किन्तु पटादौ घटशब्दव्यवहारः न क्रियते। तत्र तादृशव्यवहारे तत्प्रवृत्तौ निमित्तं किं घटत्वादिकम्। अयं कम्बुग्रीवादिमत् पदार्थः घटः, अयं तन्तुसमवायात्मकः द्रव्यविशेषश्च पटः। तर्हि घटः न पटः, पटः न घटः, तत्र एतादृशप्रवृत्तौ किन्निमित्तमासीत् घटत्वमेव। कथं कम्बुग्रीवादिमद्द्रव्ये घटत्वमस्ति, पटत्वं नास्ति। तन्तुसमवायात्मके द्रव्ये पटत्वमस्ति, घटत्वं नास्ति। अतः प्रवृत्तौ जन्निमित्तं भवति। जम् आधारीकृत्य प्रवृत्तिः अस्माभिः लोकव्यवहारे भवति। तादृश्यां प्रवृत्तौ जज्जत् कारणीभूतं तत्त्वं जज्जन्निमित्तं तत्सर्वं प्रवृत्तिनिमित्तपदेन ग्राह्यं। प्रवृत्तिनिमित्तं तावद् व्यापकम्। एवञ्च तत्र तस्य तादृशस्य प्रवृत्तिनिमित्तस्य आश्रयः यः भवति घटपटादिरूपपदार्थः, द्रव्यभूतः पदार्थः एव आश्रयः। तस्मिन् आश्रये सः धर्मः समवायेन तिष्ठति। समवायेन शक्तिगृहे वा प्रकारतया भासमानो कश्चन धर्मविशेषः एव प्रवृत्तिनिमित्तभूतः। तस्य लक्षणं सामान्यतया यदि कर्तुं शक्यते तदा प्रवृत्तिनिमित्तस्य इदं लक्षणं करणीयं। वाच्यत्वे सति, वाच्यवृत्तित्वे सति, वाच्योपस्थितीयप्रकारताश्रयत्वं प्रवृत्तिनिमित्तत्वम् इति लक्षणं सामान्यतया इदं लक्षणं प्रवृत्तिनिमित्तस्य आगतं। प्रथमं किं भवति प्रवृत्तिनिमित्तं, तत्र त्रीणि कारणानि भवन्ति। त्रिषु कारणेषु सत्सु अयं प्रवृत्तिनिमित्तः इति व्यवहारः कर्तुं शक्यः। घटत्वं प्रवृत्तौ निमित्तम् इति व्यवहारः कर्तुं शक्यं यदि त्रीणि कारणानि भवन्ति। प्रथमं कारणं वाच्यत्वे सति, द्वितीयं कारणं वाच्यवृत्तित्वे सति, तृतीयं कारणं वाच्यतया उपस्थितीयप्रकारताश्रयत्वं। यस्य प्रथमं परिचयः प्रवृत्तिनिमित्तस्य वाच्यत्वे सति इति प्रथमं परिचयः। यथा समन्वयः अस्माभिः क्रियते। घट कम्बुग्रीवादिमत् घटे द्रव्ये घटपदेन घटत्वविशिष्टः घटः वाच्यः, घटशब्देन किं वाच्यः घटत्वविशिष्टः घटः वाच्यः। तादृशे घटत्वविशिष्टे घटे वाच्ये तर्हि वाच्यत्वे सति वाच्यत्वं कुत्र अस्ति, घटत्वेपि अस्ति घटेपि अस्ति। तद्विशिष्टः यः संसर्गः समवायः तत्रापि वाच्यत्वं तिष्ठति।
तर्हि वाच्यत्वे सति वाच्यत्वं घटत्वे आगतं घटेपि आगतम् अस्तु किन्तु वाच्यत्वं घटत्वे आगतं वाच्यत्वे सति द्वितीयं प्रथमं परिचयः वाच्यत्वे सति इदं गतं वाच्यत्वे सति इत्येतावत् लक्षणं घटत्वे गतं यतोहि घटत्वं वाच्यम् अतः वाच्यत्वं घटत्वे अस्ति इससे वाच्यत्वे सति द्वितीयं वाच्यवृत्तित्वे सति यह वाच्यः तस्मिन् वाच्ये घटत्वस्य वृत्तिः स्यात् घटत्वं तत्र तिष्ठेत् तो वाच्यत्वे सति घटत्वं वाच्यः वर्तते घटत्वं वाच्यं तर्हि वाच्यत्वं घटत्वे वाच्यत्वे सति वाच्यः घटः द्रव्यपदार्थः घटः वाच्यः तस्मिन् वाच्ये घटत्वं वर्तते तस्मात् घटत्वे वाच्यवृत्तित्वमपि वर्तते वाच्यः घटः तन्निष्ठ आधारता निरूपित आधेयत्वमपि घटत्वे वर्तते अतः वाच्यवृत्तित्वमपि घटत्वे वाच्यत्वमपि घटत्वे इति सत्यन्तं पदद्वयं लक्षणद्वयं गतं तृतीयं कारणं किमस्ति उपस्थितीय प्रकारताश्रयत्वम् उपस्थितीय वाच्यतया उपस्थितीय प्रकारताश्रयत्वं घट शब्देन वाच्यः वाच्यं यद् घटत्वं तच्च घटत्वं तस्मिन् घटत्वे उपस्थितीय प्रकारतापि विद्यते यतोहि घटत्वस्य प्रकारतया उपस्थितिः घटस्य विशेषतया उपस्थितिः घट शब्दस्य वृत्तिः घटत्व विशिष्टे घटे तर्हि घटत्व विशिष्टे घटे यदि घट शब्दस्य वृत्तिः तर्हि उपस्थितीय प्रकारता घटत्वे उपस्थितीय विशेषता च घटे अतः उपस्थितीय प्रकारता श्रयत्वमपि घटत्वे अतः लक्षणत्रयं गतं वाच्यत्वमपि घटत्वे वर्तते वाच्यः यः घटः तद् निरूपित वृत्तित्वमपि घटत्वे वर्तते उपस्थितीया या घटत्वनिष्ठ प्रकारता तादृश प्रकारता श्रयत्वमपि घटत्वे वर्तते तस्मात् घटत्वं घट पदार्थस्य प्रवृत्तिनिमित्तम् तर्हि वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्यतया उपस्थितीय वाच्योपस्थितीय प्रकारताश्रयत्वं प्रवृत्तिनिमित्तत्वम् एतावल्लक्षणं व्यापकत्वेन एतावल्लक्षणम् अन्येषु ग्रन्थेषु आगतं संक्षेपेण प्रवृत्तिनिमित्तस्य लक्षणं मया उपस्थापितं यतोहि एतादृशी आकाङ्क्षा केषाञ्चित् आसीत् किन्तु ग्रन्थे इदानीं किम् आगच्छति केषाञ्चित् विदुषाम् अयमपि आशयः आसीत् यत् नागेशभट्टेन प्रवृत्तिनिमित्त तदाश्रयभूतः प्रातिपदिकार्थः अंगीकृतः किन्तु नीतोपस्थितक प्रातिपदिकार्थः इति भट्टोजीदीक्षिताभिमतस्य प्रातिपदिकार्थस्य खण्डनं कथं कृतं तत्र दूषणानि कानि सन्ति भट्टोजीदीक्षिताभिमते नियतोपस्थितक प्रातिपदिकार्थः इति स्वरूपे कानि दूषणानि सन्ति इति ह्यः पाठे नैव तत्र दूषणानि आगतानि सन्ति अतः केषाञ्चित् विदुषाम् एतादृशी इच्छा आसीत् यत् प्राचीनमतखण्डनाय कानि दूषणानि सन्ति तानि दूषणान्यपि अत्र उपस्थाप्यानि तत्र कर्तव्यानि इति आशयः आसीत् किन्तु अग्रे मया ह्यः नीतोपस्थितक प्रातिपदिकार्थः इति भट्टोजीदीक्षिताभिमतस्य प्रातिपदिकार्थस्य उपस्थापनं कृतं नागेशस्यापि उपस्थापनं कृतं ततः प्रागपि प्राचीनमतं प्रातिपदिकार्थः सत्ता इत्यस्यापि उपस्थापनं कृतं मतत्रयस्य ह्यः मया उपस्थापनं कृतं प्रक्रियाकौमुदीकारस्य मतं प्रातिपदिकार्थः सत्ता दीक्षितस्य मतं नीतोपस्थितकः प्रातिपदिकार्थः नागेशभट्टस्य मतं प्रवृत्तिनिमित्त तदाश्रयः इति त्रीणि मतानि प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्र घटक प्रातिपदिकार्थ पदेन त्रीणि मतानि मया उपस्थापितानि तत्र दूषणानि नैव दत्तानि तत्र कारणं किमासीत् यतोहि स्वयं नागेशभट्टः दीक्षित मतम् अग्रे स्वकीयं मतम् उपस्थाप्य खण्डयिष्यति ह्यः केवलं स्वकीयं मतं नागेशेन उपस्थापितं केषाञ्चित् मतानां खण्डनं तेन नैव विहितम् अतः स्वकीयं मतम् उपस्थाप्य स्वकीयस्य मतस्य परिचयं कारयित्वा इदानीं तत्र किं प्राचीनमतं प्रक्रियाकरणमतं समीचीनमस्ति न वा आहोसित दीक्षितमतं समीचीनम् अस्ति न वा इति विषये समीक्षा स्वयमेव नागेशेन करिष्यते अतएव मया तत्र केवलं मतोपस्थापनं ह्यः कृतं तत्र समीक्षा नैव विहिता इदानीं स्वयमेव ग्रन्थकारः प्राचीनमतस्य प्रक्रियाकौमुदीकारस्य मतस्य वा इदानीं तावत् समीक्षा क्रियते केवलं मतत्रयस्य उपस्थापनं नागेशेनापि कृतं मयापि तस्य विचारणा कृता अतः भवन्तः एवं तावद् अवगच्छन्तु यत् कानि प्रातिपदिकार्थविषये मौलिकानि मतानि सन्ति सम्प्रत्येव तत्र इतः अध्यापनात् प्राग् अहं तत्र पूजायाम् आसं तस्मिन्नेव काले
जगद्गुरु रामभद्राचार्यस्य दूरभाषसङ्केतः मम पार्श्वे आगतः आसीत्। एतस्मिन् विषये एव तैः चर्चा कृता यत् मौलिकं मतं परित्यज्य केवलं तत्र परिष्कारपक्षे वयं गच्छामः। मया उक्तं समीचीनं, परिष्कारपक्षोऽपि समीचीनः, किन्तु मौलिकं परित्यज्य यदि परिष्कारः तदा सः परिष्कारः नास्ति। अतः मौलिकम् उद्भाव्य मौलिकस्य ग्रन्थस्य मूलग्रन्थस्य सम्यक्तया विचारं कृत्वा तदनन्तरं परिष्कारे गन्तव्यमिति समीचीनं। भवताम् आचार्याणां जनमतं तत् समीचीनम्। अतएव मया केवलं मौलिकानि तथ्यानि उपस्थापितानि। प्रक्रियाकौमुदीकारः कथयति प्रातिपदिकार्थः सत्ता, दीक्षितः कथयति नीतोपस्थितकः, नागेशः कथयति प्रवृत्तिनिमित्ततदाश्रय। एवं सामान्यतया श्रीमद्भिः आदौ ज्ञेयं यत् प्रातिपदिकार्थविषये त्रीणि मतानि सन्ति। इदानीं समीक्षा कर्तव्या। त्रिषु मतेषु सत्सु कस्य मतं वरं, कस्य मतं श्रेयः, कस्य मतं समीचीनम्, एतत् सर्वम् इदानीं करणीयम्। अतएव नागेशभट्टः स्वयमेव प्रथमं प्रतिज्ञां करोति। इदानीं भवद्भिः ग्रन्थः द्रष्टव्यः। ग्रन्थकारः मौलिकग्रन्थकारः नागेशभट्टः कथयति नियमांश निवेशे तु न मानम्। नियमांश निवेशः कुत्र वर्तते? नागेशभट्टः एवं न कथयति इदं समीचीनं, नियमांश निवेशे न मानम्। नैयत्य घटितं यत् प्रातिपदिकार्थ लक्षणं नीपूर्वक यम धातु घटितं यत् प्रातिपदिकार्थ लक्षणं तत्समीचीनं नास्ति। नियमांशः कुत्र निविष्टः? नियतोपस्थितकः प्रातिपदिकार्थः। आदौ दीक्षितं तावत् खण्डयति, प्रतिज्ञां करोति। तत्र तस्मिन् खण्डने कानि कानि कारणानि तैर्दत्तानि इति अन्या कथा, किन्तु आदौ तावत् प्रतिज्ञां करोति यत् नियमांश निवेशे प्रमाणं नास्ति। नागेश दीक्षितेन यम अर्थम प्रातिपदिकम न व्यभिचरति, सर्वथा प्रातिपदिकम यम अर्थम न क्वचिदपि परित्यजति। यदा कदाचिदपि अस्माभिः प्रातिपदिक पदम उच्चार्यते तदा सः अर्थः तेन साकं नैयत्तेन भासते, नियमेन भासते। एवं भूतं नियमांश निवेश घटितं यत् प्रातिपदिकार्थत लक्षणं स्वरूपं तन्न समीचीनं प्रमाणाभावात् इति नागेशस्य प्रतिज्ञा। आदौ अन्यथा यदि खण्डनं न तावत् कुर्यात् सः तदा एतस्य मतस्य कः उपयोगः? प्रवृत्तिनिमित्त तदाश्रयभूतः प्रातिपदिकार्थः नागेशेन अंगीकृतः, अस्य उपयोगः एव नास्ति। यतोहि प्रातिपदिकार्थलक्षणं बहूनि आगतानि इतः पूर्वम् आसन्। अतः आदौ स्वकीयं मतम् उपस्थाप्य इदानीं परकीयं मतं खण्डयति। यत् परकीय मत खण्डनं यदा भविष्यति तदा एतस्य मतस्य उपयोगित्वम् आगमिष्यति, ग्रन्थ निर्माणस्य आवश्यकत्वम् आगमिष्यति। अतएव इदानीं कथयति न मानं न प्रमाणम्। तस्मात् नीतोपस्थितकः प्रातिपदिकार्थः इति नैयत्तेन घटितः, नैयत्तेन घटितस्य प्रातिपदिकार्थस्य आवश्यकता नास्ति प्रमाणाभावात्। तत्र अग्रे कथयति कथं न प्रमाणम् अस्ति। प्रमाणं स्वयमेव कैयटः एव कथयति प्रदीपटीकायां। तस्मात् प्रमाणमस्तेव कथं नागेशः प्रतिजानीते नियमांश निवेशे न मानम्। अतएव अग्रे कथयति सर्वाभिप्राय इदमेव अभिप्रेत्य नागेशः दीक्षितात् प्राक् प्रक्रियाकौमुदीकारः आचार्य रामचन्द्राचार्यः, तस्य प्रक्रियाकौमुदीकारस्य व्याख्याकारः पंडितः शेषश्रीकृष्णः, एवञ्च प्रक्रियाकौमुदीकारस्य अन्यः व्याख्याकारः तावद् आचार्य तस्य पौत्रः वैकुण्ठ तस्य पौत्रः। तर्हि प्रथमं तावत् प्रक्रियाकौमुद्यां मौलिके मूलग्रन्थे प्रक्रियाकौमुद्यां यद् आसीत् प्रातिपदिकार्थः सत्ता इति मतम् आदौ स्वप्रमाणतया स्वस्मिन् मते प्रमाणत्वेन इदानीं नागेशेन उपन्यस्यते। तर्हि इदानीं कथयति यत् नियमांश निवेशे न मानम् इदमेव अभिप्रेत्य वृत्तौ वृत्तिग्रन्थेषु प्रक्रियाकौमुदी अपि वृत्तिग्रन्थः एवञ्च काशिकादिवृत्तिग्रन्थः। अतएव न दीक्षितात् प्राक् दीक्षित निरूपणात् प्राक् ये केचनपि वृत्तिग्रन्थाः बभूवुः तेषु वृत्तिग्रन्थेषु प्रातिपदिकार्थपदेन क्वचिदपि नीतोपस्थितकः प्रातिपदिकार्थः केनापि आचार्येण नैव अङ्गीकृतः। केवलम् एकाकी दीक्षितः एव एतादृशः अस्ति यत् प्रातिपदिकार्थे स्वकीयं वैदुष्यम् अतिरिक्तं वैदुष्यम् उपस्थापयति।
इतः पूर्वं केनापि विदुषा वैयाकरणेन केनापि विदुषा स्वकीये ग्रंथे वृत्तिग्रंथे प्रातिपदिकार्थपदेन नीतोपस्थित का प्रातिपदिकार्थः इति न लिखितः न वा अंगीकृतः। केवलं दीक्षितः एतावान् आचार्यः आगतः यत् कथयति यत्र प्रातिपदिकार्थपदेन एवं तावद् गृहीतव्यः। अतएव कथयति सर्वप्रथमं नागेशः एवं तावत् कथयति यद् मन्मते प्रक्रियाकाराः इदानीं तिष्ठन्तः सन्ति। अन्येपि प्रागवर्तिनः आचार्याः मया सह इदानीं तिष्ठन्तः सन्ति। तर्हि न केवलम् अहम् एकाकी प्रवृत्तिनिमित्त तदाश्रयभूतस्य प्रातिपदिकार्थस्य तत्र मतं यद् अस्माभिः अङ्गीक्रियते अहम् एकाकी अस्मि, अपि तु दीक्षितात् प्राग्वर्तिनः सर्वेपि आचार्याः मन्मतम् एव तावद् अङ्गीकृतम् आसीत्। सर्वैः आचार्यैः मन्मतमेव अङ्गीकृतं स्यात् आसीत्। किन्तु तत्र कारणं यदि दीक्षितात् प्राक् नागेशाभिमतमेव अंगीकृतं सर्वैराचार्यैः तर्हि नागेशस्य कोपयोगः? तर्हि इदानीं स्वकीयम् उपयोगित्वमपि वर्णयति नागेशः। यत् प्राचीनग्रन्थेषु दीक्षितात् प्राक् प्राचीनग्रन्थेषु यद्यपि मदीयमेव मतम् आसीत् किन्तु तस्मिन् मते न्यूनता आसीत्। मदीय मतस्यैव मम मतस्यैव विस्फोरणं प्रक्रिया कौमुदीकार प्रभृतिभिः सर्वैरपि आचार्यैः विस्फोरणं कृतं किन्तु तत्र न्यूनता आसीत्। अतः तां न्यूनतां परिहरितुं शेखरस्य आवश्यकता आसीत्। अतएव शेखरग्रन्थः मया विरचितः अयं ग्रन्थः। यतोहि प्रक्रियाग्रन्थेषु न्यूनता आसीत्। इदानीं न्यूनतां परिहर्तुम् आह नागेशः। अतएव इदानीं कथयति इदम् अभिप्रेत्य वृत्तौ इदमभिप्रेत्य प्रात नियमांस निवेशे नमानम इत्याकारकम अभिप्रायम मनसि कृत्य वृत्तिग्रंथे नीतोपस्थित का प्रातिपदिकार्थः केनापि विदुषा अभ्युपेतः नास्ति न स्वीकृतः केनापि विदुषा इति सर्वं मनसि कृत्येव वृत्तौ वृत्तिग्रंथे लिखितमस्ति प्रातिपदिकार्थः सत्ता इत्युक्तम्। न केनापि लिखितं नीतोपस्थित का प्रातिपदिकार्थः सर्वैः लिखितं प्रातिपदिकार्थः सत्ता। सत्ता इति इत्यस्य अर्थः प्रवृत्तिनिमित्तं। सत्ता प्रवृत्तिनिमित्तस्य उपलक्षणं न तो सत्तापदेन केवलं जातिः, अन्यथा आकाशे आकाशत्वं जातिः नास्ति किन्तु प्रवृत्तिनिमित्तम् अस्त्येव। अतः अत्र सत्ता इति व्यापकत्वेन सादृश्यात्। यथा सत्ता व्यापिका तथा प्रवृत्तिनिमित्तमपि व्यापकम्। अतः व्यापकत्व रूप सादृश्यम् आदाय सत्तापदेन अत्र ग्रंथे तत्र ग्रंथे प्राचीन ग्रंथे सत्तापदेन प्रवृत्तिनिमित्तस्य ग्रहणं करणीयम्। तर्हि दीक्षितात् प्रागवर्तिनः सर्वेपि आचार्याः तत्र प्रवृत्तिनिमित्तं प्रातिपदिकार्थः एवं भूतं प्रातिपदिकार्थस्वरूपम् अंगीकृतवन्तः सर्वेपि आचार्याः। तर्हि प्रवृत्तिनिमित्तमात्रं प्रातिपदिकार्थलक्षणम् अंगीकृतवन्तः इति सर्वेपि आचार्याः। तर्हि तत्र न्यूनता आसीत्। कीदृशी न्यूनता? प्राचीनाचार्यैः केवलं प्रवृत्तिनिमित्तमात्रम् उक्तम् आश्रयः नोपात्तः इति न्यूनता आसीत्। अतः तां न्यूनतां परिहर्तुं नागेशभट्टः आह प्रवृत्तिनिमित्ताश्रयः। तस्मिन् ग्रन्थे दीक्षितात् प्रागवर्तिषु ग्रन्थेषु तत्र केवलं सत्ता इति प्रातिपदिकार्थः यस्य स्वरूपं प्रवृत्तिनिमित्तम् एतावत् एवासीत्। आश्रयस्य ग्रहणं नासीत्। तस्मिन् ग्रन्थे न्यूनता आसीत् किन्तु एकांशे सादृश्यम् आसीत्। तैरपि प्रवृत्तिनिमित्तम् अंगीकृतं प्राचीनाचार्यैः मयापि अंगीक्रियते इति सादृश्यमाति। मया अधिकं स्वीक्रियते प्राचीनाचार्यापेक्षया प्राचीनमता ततोप्यधिकम् अस्माभिः अंगीक्रियते इति अन्या कथा। किन्तु प्रवृत्तिनिमित्त एतावल्लक्षणे तत्र साहचर्यम् आसीत्। तर्हि मया सह अनेके आचार्याः तिष्ठन्ति, प्रक्रियाकाराः अनेके तिष्ठन्ति किन्तु नीतोपस्थित का प्रातिपदिकार्थः इति दीक्षितैः सह केचनपि आचार्याः न भवन्ति, न केचन स्वीकुर्वन्ति। अतः मीमांस निवेशे किमपि प्रमाणं नास्ति। यतोहि दीक्षितैः साकं केचनपि अन्ये केचनपि आचार्याः न तावत् तिष्ठन्तः सन्ति, न तावत् एतादृशं मतम् अङ्गीकुर्वन्ति। अतः केवलम् एकाकी दीक्षितः एव एवं भूतं मतम् अङ्गीकरोति। अतः इदं मतं न ग्राह्यम्।
अतएव प्रक्रिया कौमुदी ग्रंथेषु अन्येषु च वृत्तिग्रंथेषु सत्ता इति प्रवृत्ति अतएव उक्तम प्रातिपदिकार्था सत्ता सत्ता इति प्रवृत्ति निमित्तोपलक्षणम। अग्रे कथयति आश्रयस्तु तदाक्षिप्तत्वात् न प्रक्रिया ग्रंथेषु पृथग् उक्तः। मूल प्रक्रिया ग्रंथेषु रामचंद्राचार्य विरचितेषु ग्रंथेषु अन्येषु वृत्तिग्रंथेषु केवलं सत्ता इत्युक्तं यस्य तात्पर्यमासीत् प्रवृत्ति निमित्तं व्यापकत्वेन सादृश्यात् उपलक्षणम्। किंतु आश्रयः इति नोक्तः प्रक्रिया ग्रंथेषु वृत्तिग्रंथेषु आश्रयः नोक्तः कथम आक्षिप्तत्वात्। यतो हि सत्ता निराश्रिता न तिष्ठति प्रवृत्ति निमित्तं सर्वथा यद किंचित आश्रितमेव भवति आश्रय मंतरा क्वचिदपि प्रवृत्ति निमित्तं स्थातुं नैव शक्नोति न वा स्थास्यति क्वचित्। अतः निराधीना सत्ता अधिष्ठान रहिता सत्ता तावत् न भवति। अतः सत्तया अधिष्ठानस्य आक्षेपः अतः आक्षेपात् आश्रयस्य अधिष्ठानस्य आश्रयभूतस्य अधिष्ठानस्य ग्रहणं भविष्यति। अतएव प्रक्रिया ग्रंथेषु वृत्तिग्रंथेषु पृथक्तया आश्रयस्य उपादानं न केनापि आचार्येण कृतम्। अतः तत्र न्यूनता आसीत् तामेव स्पष्टतया तां न्यूनतां परिहर्तुं मया अत्र सब स्पष्टतया मया उक्तम्। आक्षेपस्य अवसरः मया न दत्तः स्पष्टतया मया उक्तः प्रवृत्तिनिमित्त तदाश्रयः। तत्र न्यूनता आसीत् आक्षेपस्य आवश्यकता आसीत् प्रक्रियाग्रन्थेषु आक्षेपः करणीयः आसीत्। अत्र आक्षेपस्य नायम् अवसरः अस्माभिः प्रवृत्तिनिमित्त तदाश्रयः द्विकं प्रातिपदिकार्थः अस्माभिः अङ्गीक्रियते। द्विकं प्रातिपदिकार्थः तर्हि एकं प्रातिपदिकार्थः प्रक्रियाग्रन्थेषु स्वीकृतः स्पष्टतया आसीत् एकस्य आक्षेपः तैः विहितः इति नागेशः इदानीं प्रतिपादयितुम् इच्छति। किन्तु मया द्विकं प्रातिपदिकार्थः अस्पष्टतया अङ्गीकृतः आक्षेपस्य अवसरः अस्माभिः न तावत् प्रदास्यते। अतएव आश्रयन्तु तदाक्षिप्तत्वात् न पृथग् उक्तः। एवञ्च नागेशमते बहवः आचार्याः इदानीं स्वकीयं साहाय्यं कुर्वन्ति। यथा अहं प्रवृत्तिनिमित्तदाश्रयम् अङ्गीकरोमि अन्येपि बहवः प्राक्रियाग्रन्थाचार्याः अङ्गीकुर्वन्ति। अतः इदं मतम् अत्यन्तं तावत् श्रेष्ठतरम्। अतएव यदि प्रातिपदिकार्थशब्देन प्रातिपदिकार्थलिङ्गपरिमाणवचनित सूत्रघटकप्रातिपदिकार्थमात्र इति वाक्यद्वारा यदि अस्माभिः प्रवृत्तिनिमित्ततदाश्रयमात्रम् अङ्गीक्रियते अन्यत् न किमपि अङ्गीक्रियते तदा एतस्य प्रातिपदिकार्थमात्रे इत्यस्य वाक्यस्य कानि कानि उदाहरणानि सन्ति तदा नागेशः कथयति प्रातिपदिकार्थ इत्यस्य अलिङ्गाः लिङ्गप्रवृत्तिनिमित्तकाः अव्ययादयः एवं भूताः उदाहरणत्वेन अङ्गीकृताः शब्दाः सन्ति। यथा अलिङ्गाः उच्चैः नीचैः लिंग प्रवृत्ति निमित्तकाः शब्दाः स्त्री पुमान् नपुंसकम् अतएव अलिंगाः लिंग प्रवृत्ति निमित्तकाश्च अव्यय पुमादयः प्रातिपदिकार्थ इत्यस्य नागेश मते उदाहरणम्। दीक्षित मते कृष्णः श्रीः ज्ञानम् इति उदाहरणम् उच्चैः नीचैः कृष्णः श्रीः ज्ञानम्। किन्तु नागेश मते कृष्णाश्री ज्ञानं प्रातिपदिकार्थस्य उदाहरणं नास्ति। कथं प्रवृत्तिनिमित्त तदाश्रयातिरिक्तस्य कृष्णः इत्यत्र पुंस्त्वस्य श्रीः इत्यत्र स्त्रीत्वस्य ज्ञानमित्यत्र नपुंसकस्य आधिक्यात्। अतः आधिक्यं लिंगं तत्र अधिकं भासते मात्रपदेन तस्य व्यवच्छेदः। अतः प्रातिपदिकार्थमात्रे प्रथमा न प्राप्ता तस्मादेव लिंगग्रहणम्। अतः कृष्णश्री ज्ञानं तटः तटी तटम् अनियतलिङ्गकाः सर्वेपि शब्दाः लिंगाधिक्यस्य उदाहरणभूताः सन्ति इति नागेशः कथयति। भवन्तः शृण्वन्तु। प्रौढसिद्धान्तकौमुदी निर्माणाय प्रौढ़ सिद्धांत कौमुदी काचित् कौमुदी भवेत् कश्चन ग्रंथः आगच्छेत् इति बहुवर्षेभ्यः पूर्वं मम मनसि कश्चन संकल्पः आगतः आसीत् यत् यथा लघु सिद्धांत कौमुदी वैयाकरण सिद्धांत कौमुदी तदा प्रौढ़ सिद्धांत कौमुदी प्रौढ़ावृत्तिः समग्र यावन्ति सूत्राणि सर्वेषां सूत्राणां प्रौढ़ावृत्तिः भवेत्। तदर्थं पंचवर्षेभ्यः प्राक् कश्चन प्रयासः अस्माभिः कृतः।
संज्ञा प्रकरणात् कारकम यावन्ति सूत्राणि भवन्ति सर्वेषां सूत्राणां परिष्कृता वृत्तिः मया निर्मिता। इदानीं प्रकाशिता नास्ति किन्तु वृत्तिः तस्यां वृत्तौ प्रातिपदिकार्थलिंग परिमाण वचन मात्रेति सूत्रस्य वृत्तिलेखने मया किम् उक्तं? मया उक्तं प्रातिपदिकार्थः सत्ता, सत्ता इति आश्रयस्य आक्षेपात् आश्रयस्य आक्षेपाल्लाभः, अतः प्रवृत्ति निमित्त तदाश्रय नागेशस्य जनमतं परिष्कृतम् आसीत्। यतो हि मीमांस निवेशे प्रमाणं नास्ति, खण्डनम् अग्रे आगच्छति। अतः एतादृशी परिष्कृता वृत्तिः। लिंगाधिक्ये इत्यस्य उदाहरणानि अन्ये सर्वेपि शब्दाः कृष्णः श्रीः ज्ञानं लिंगाधिक्यस्य उदाहरणानि इति नागेशेन इदानीं प्रतिपादितम्। इदानीं प्रातिपदिकार्थस्य नागेशमते कानि कानि उदाहरणानि, लिंगाधिक्यस्य नागेशमते कानि कानि उदाहरणानि भवद्भिः सर्वैः अवगतम्। उच्चैः नीचैः स्त्री नपुंसकं पुमान् प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणानि, कृष्णः श्रीः ज्ञानं तटः तटी तटं लिंगाधिक्यस्य उदाहरणानि भवद्भिः सम्यक्तया अवगतम्। इदानीं ध्यानं देयं कथमिति। परिमाणमात्रे इत्यस्य नागेशमते किम् उदाहरणं? मया पूर्वमुक्तमासीत् यत् परिमाणमात्रे इत्यस्य दीक्षितमते उदाहरणं द्रोणो व्रीहिः। दीक्षितेन तावत् परिमाणार्थे प्रथमा अंगीकृता परिमाणग्रहण सामर्थ्यात्। यतो हि द्रोणशब्देन प्रातिपदिकार्थे प्रथमा सिद्धा एव आसीत्, किन्तु यदि प्रथमा प्रातिपदिकार्थे स्यात् तदा व्रीहावपि प्रातिपदिकार्थे प्रथमा नामार्थनामार्थयोर् अभेदेव स्यात्। अभेदातिरिक्तः सम्बन्धः अभ्युत्पन्नः, तस्मात् अभेदः स्यात्, अभेदश्च बाधितः। तथा द्रोणो व्रीहीति वाक्यस्य साधुत्वं न स्यात्। तस्य वाक्यस्य अभीष्टशाब्दबोधाय परिमाणार्थे प्रथमा दीक्षितेन अंगीकृता। इदानीं नागेशः खण्डयति। परिमाणार्थे प्रथमा इति उदाहरणं इत्यस्य द्रोणो व्रीहीति उदाहरणं समीचीनं नास्ति। परिमाणमात्रे प्रथमा इति वाक्यं यथा प्रातिपदिकार्थ मात्र शब्दस्य प्रत्येकं योगः, प्रातिपदिकार्थमात्रे प्रथमा, लिंगमात्रे प्रथमा, परिमाणमात्रे प्रथमा। किन्तु परिमाणमात्रे प्रथमा इत्यस्य उदाहरणं नास्ति द्रोणो व्रीहिः। कथम्? इदानीं विचार्यतां। विचार्यच्च नागेशः कथयति, यदि प्रवृत्तिनिमित्त तदाश्रय रूपः प्रातिपदिकार्थः तदा द्रोणशब्दात् प्रथमा प्रातिपदिकार्थे नैव आगता भविष्यति। यतो हि प्रवृत्तिनिमित्त तदाश्रय द्रोणत्वमेव तावत् प्रातिपदिकार्थः वर्तते इति। द्रोणत्वं द्रोणश्च, तो द्रोणत्वविशिष्टः द्रोणः तत्र प्रवृत्तिनिमित्त तदाश्रयः एव प्रातिपदिकार्थः। एतद् अतिरिक्तं यत् परिमाणत्वेन परिमाणं द्रोणशब्दात् भासते तच्च प्रवृत्तिनिमित्त तदाश्रयातिरिक्तं परिमाणम्। यदि प्रवृत्तिनिमित्त तदाश्रयातिरिक्तं तर्हि तत्र प्रातिपदिकार्थमात्रे इत्यनेन प्रथमा न प्राप्ता। श्रूयतां सावधानेन, ग्रन्थे क्लेशः। ग्रन्थकारः कथयति, यदि प्रातिपदिकार्थपदेन प्रवृत्तिनिमित्त तदाश्रय मात्रस्य ग्रहणं तर्हि द्रोणशब्दात् कस्य अर्थस्य उपस्थापनं भवति? द्रोणत्व परिमाणस्य। परिमाणाभिन्नो द्रोणत्व विशिष्टः द्रोणः। द्रोणशब्देन उपस्थितं यत् परिमाणं तस्य परिमाणस्य अन्वयः द्रोणे भवति, द्रोणपदार्थे भवति अभेदेन। स च भेदः आकाङ्क्षाभास्यः। अतः द्रोणाभिन्नं परिमाणं द्रोणत्व विशिष्टं, द्रोणत्वं प्रवृत्तिनिमित्तं। यद्यपि परिमाणत्वमपि तत्र वर्तते, किन्तु परिमाणत्वं समनियत धर्मः, समनियतयोः उभयोः धर्मयोः सतोः अत्यन्तं लघुभूतः यः धर्मः भवति स एव धर्मः तस्य अवच्छेदकः। एतावता यदि अवच्छेदकः तर्हि लघीयान् धर्मः द्रोणत्वं, द्रोणत्वमेव द्रोणपदार्थस्य प्रवृत्तिनिमित्तं, न परिमाणत्वम्। अतः परिमाणत्वं प्रवृत्ति निमित्तं नास्ति। अतः परिमाणत्वेन भासमानं यत् परिमाणं तच्च परिमाणं लिंगवत् द्रोण पदार्थे अन्वितं भवति। यदि लिंगवत् यथा कृष्णादिषु उपस्थापितं यत् पुष्पविशिष्टं कृष्णत्वविशिष्ट कृष्णपदार्थः तस्मिन् कृष्णपदार्थे पुष्पं यथा अन्वितं भवति स्वरूपतः, तथैव परिमाणत्वेन भासमानं परिमाणम् अभेदेन द्रोणपदार्थे अन्वितं लिंगवद् विशेष्यान्वयी। यथा लिंगम स्वस्मिन् विशेषे अन्वितं भवति लिंगम विशेषान्वयी, तथैव परिमाणत्वेन परिमाणं द्रोणपदेन उपस्थापितं यत् तद् द्रोणपदार्थान्वयी विशेषान्वयी। अतः प्रवृत्तिनिमित्त तदाश्रय मात्रस्य अभानात् परिमाणस्य आधिक्यात्
प्रातिपदिकार्थे प्रथमा न प्राप्ता इति नागेशाभिप्रायः। दीक्षितस्य अभिप्रायः आसीत् प्रातिपदिकार्थे प्रथमा प्राप्ता, नागेशस्य अभिप्रायः प्रातिपदिकार्थे प्रथमा न प्राप्ता। कथम प्रवृत्ति निमित्त तदाश्रयातिरिक्तस्य परिमाणत्वेन परिमाणस्य अधिकस्य सत्वात्। अतः नागेशमते प्रातिपदिकार्थे प्रथमा न प्राप्ता, अतः प्रातिपदिकार्थे प्रथमा न प्राप्ता तदा द्रोण शब्दात् प्रथमा कथम आगमिष्यति। यथा तटः तटी तटम कृष्णः इत्यत्र नागेशमते प्रथमा न प्राप्ता आसीत् पुंस्त्वस्य अधिकस्य सत्वात्। तदर्थं किं कृतम् आसीत्, प्रातिपदिकार्थ लिंगमात्रे सूत्रे लिंगग्रहणं कृतम् आसीत्। तो यथा तटः तटी तटम कृष्णः श्री ज्ञानम् इत्यत्र प्रथमायाः प्राप्तिः नासीत्, तदर्थं प्रथमा उत्पादनार्थं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इत्यस्मिन् सूत्रे यथा लिंगग्रहणं तथैव परिमाणस्य अधिकस्य सत्वात् द्रोण शब्दात् खारी शब्दात् आढ़क शब्दात् अत्र प्रथमा न प्राप्ता तत्र प्रथमा यथा स्यात् तदर्थं सूत्रे परिमाणग्रहणं। तत्र लिंगग्रहण सामर्थ्यात् प्रातिपदिकार्थे प्रथमा भवति लिंगस्य आधिक्यं सोढव्यं। लिंगग्रहण सूत्रे लिंगग्रहण सामर्थ्यात् तथैव परिमाणग्रहण सामर्थ्यात् अत्र परिमाणस्य आधिक्यं सोढव्यं। यदि परिमाणस्य आधिक्यं सोढव्यं तर्हि परिमाणस्य आधिक्यस्य सत्त्वेपि प्रातिपदिकार्थे प्रथमा भविष्यति इति नागेशाभिप्रायः। यदि प्रातिपदिकार्थे प्रथमा आगता तर्हि द्रोण शब्दात् प्रातिपदिकार्थे प्रथमा आगता, किंतु यदा एतस्य पदस्य पदान्तरेण साकं व्रीहिणा साकं यदा वाक्यम आगमिष्यति अन्वयो भविष्यति तदा कथम अन्वयः इति एतस्य कथा तु अन्या, किंतु इदानीं प्रथमं तावत् संस्कारः कर्तव्यः, प्रथमा कथम आगन्तव्या भवति इति विचारः कर्तव्यः। अतः द्रोण शब्दात् परिमाणग्रहण सामर्थ्यात् स्वार्थे प्रथमा प्रातिपदिकार्थे प्रथमा न प्रमाणार्थे परिमाणार्थे प्रथमा इति नागेशाभिप्रायः। इदानीं ग्रन्थः द्रष्टव्यः। सर्वं लिखितं मया किमपि नूतनं नोच्यते, किमपि नावीन्यं नास्ति, केवलं गुरूणां सन्निधौ यत् किमपि अनुभूतं स्वाध्यायेन तपसा च, यतो हि विद्या धर्मेण शोभते, तपसा च यत् किमप्यनुभूतं तदेव भवतां पुरतः अहम् उपस्थापयामि। किमपि नावीन्यं नास्ति, केवलं ग्रन्थे आगतं ग्रन्थस्य विस्फोरणं कथं करणीयम् इति सर्वं तपसा आगच्छति, सर्वं तपसा साध्यम्। अतः ये केचन विद्वांसः विद्यां ज्ञानं धारयन्तः सदाचारिणः भवन्ति तेषाम् एव चारित्र्यं सर्वथा ग्राह्यम्। अतएव इदानीं लिखति ग्रंथकारः द्रष्टव्यः। द्रोणत्वादि प्रवृत्ति निमित्तकानां ग्रंथे आगच्छति परिमाणग्रहणं किमर्थं नागेशाभिमते एतत् प्रतिपादयितुं स्वयमेव नागेशः लिखति। द्रोणत्वादि प्रवृत्ति निमित्तकानां द्रोणादि शब्दानां, द्रोणः खाली आड़कम इत्यादि शब्दानां एतेषां शब्दानां उपस्थापितं यद् द्रोणत्व विशिष्टः द्रोण पदार्थः तस्मिन् द्रव्ये यद् द्रोणत्वं तदेव प्रवृत्ति निमित्तं। तो द्रोणत्वं प्रवृत्ति निमित्तकानां, द्रोणत्वं प्रवृत्ति निमित्तं, खारीत्वं प्रवृत्ति निमित्तकं जेषां द्रव्यानां तद्बोधकाः ये शब्दाः। अतः द्रोणत्वादि प्रवृत्ति निमित्तकानां द्रोणादि शब्दानां परिमाणत्वेन परिमाणमपि लिंगवत् विशेष्यान्वयी इत्यर्थः। पूर्वमुक्तमपि अस्माभिः लिंगवत् विशेष्यान्वयी इति दृष्टांतम वर्तते। लिंगवत्, लिंग की तरह। जैसे मैं आपको उदाहरण बताऊं, थोड़ी बात हिंदी से समझिए। जैसे कृष्ण शब्द है, कृष्णः, श्री ही, सब जगह ऐसे शब्द हैं। ये से कृष्ण शब्द से तीन चीजें आती हैं। कृष्णत्व आता है, कृष्ण आता है और पुंस्तव आता है। यह पुंस्तव क्या है? विशेष्यान्वयी है। इस किस विशेष में अन्वयी है? कृष्ण जो इत्याकारक मास पिंड द्रव्य है, उस द्रव्य में पुंस्तव रहता है। स्वरूपेण भासमान धर्म है या स्वरूपेण भासमान धर्म है, स्वरूपतः उसमें रहता है। तर्हि पुंस्त्वं यथा स्वस्मिन् द्रव्ये अन्वितम भवति, विशेषे द्रव्ये अन्वयी वर्तते यथा लिंगम पुंस्त्वादिकम, तथैव द्रोणत्वादि प्रवृत्ति निमित्तकानां शब्दानां परिमाणत्वेन यत् परिमाणं भासते। द्रोण शब्देन न केवलं द्रोणत्वं द्रोणः भासते, अपि तु परिमाणत्वेन परिमाणमपि भासते। तर्हि परिमाणत्वेन भासमानं यत् परिमाणं तस्य परिमाणस्य को अन्वयः? विशेषे द्रोण पदार्थे अन्वयः।
द्रोण परिमाणा भिन्नो द्रोण सच द्रोणत्व विशिष्ट। तर्हि द्रोण पदार्थे परिमाणत्वेन परिमाणम अन्वयी वर्तते तदा तत्वधिकम प्रवृत्ति निमित्त तदाश्रयापेक्षया अधिकम प्रवृत्ति निमित्तम द्रोणत्वम तदाश्रयः द्रोणः ततोप्यधिकम परिमाणत्वेन परिमाणम आधिक्यस्य व्यावृत्ति प्रातिपदिकार्थ मात्रेव प्रथमा कर्तव्या तद अधिकं चेत तदा प्रथमा न कर्तव्या। अतः द्रोण शब्दात् परिमाणम अधिकं भाषते अतः प्रथमा नैव प्राप्ता यथा कृष्णः श्री ज्ञानम तटा तटी तटम इत्यादौ प्रथमा प्राप्ता नैव आसीत् तदर्थम उपायस्माभिः कृतम् उपायः कृतः सूत्रे लिंगग्रहणम्। तथैव द्रोणः खारीयाळकम् इत्यादिषु द्रोणत्वादि प्रवृत्ति निमित्तकानां शब्दानां तावद् अधिकस्य परिमाणस्य सत्वात् तत्र प्रथमा न प्राप्ता आसीत् तदर्थं परिमाणग्रहणं। यथा लिंगग्रहण सामर्थ्यात् तटादिषु शब्देषु प्रातिपदिकार्थे प्रथमा स्वार्थे प्रथमा तथैव परिमाणग्रहण सामर्थ्यात् द्रोण शब्दात् प्रातिपदिकार्थे प्रथमा स्वार्थे प्रथमा। अतः नागेशः कथयति परिमाणग्रहणस्य इदमेव चारितार्थ्यं यथा लिंगग्रहणस्य। किन्तु दीक्षितस्य शैली भिन्ना आसीत्। मया पूर्वमेव उक्तं दीक्षितः एकत्र उदाहरणं तावत् सुबन्तं तावत् ददाति कृष्णः श्रीज्ञानं तटातरि, किन्तु परिमाणांशे वाक्यं तावत् उदाहरति। तत्र शैली भिन्ना आगता। नैयत्तेन परिमाणत्वेन परिमाणं भासते नीतोपस्थिततया प्रातिपदिकार्थः तेषां मते, किन्तु यदि सिद्धा प्रातिपदिकार्थे प्रथमा कथं न करोति यतो हि व्रीहिणा सह अन्येन संबंधेन संसर्ग अन्येन संसर्गेण परिच्छेद भावेन तावत् संसर्गः तेषाम् अभीष्टः आसीत्। तादृशस्य संसर्गस्य परिच्छेद भाव रूपस्य संसर्गस्य बोधयितुं संसर्गं बोधयितुं संसर्गस्य बोधनाय तत्र दीक्षितेन प्रयासः कृतः। तर्हि इदानीं द्रष्टव्यं परिमाणत्वेन लिंगवत् विशेषान्वयी इत्यर्थः। एवञ्च तस्य लिंगवत् प्रातिपदिकार्थत्वाभावात् यथा लिंगं प्रातिपदिकार्थः कृष्णः श्रीज्ञानम् इत्यत्र न वर्तते तथैव परिमाणत्वेन परिमाणं यद् भासते द्रोणशब्दात् तत्रापि प्रातिपदिकार्थः न वर्तते तस्य आधिक्यात् अतः प्रथमा न प्राप्ता प्रातिपदिकार्थत्वाभावात् अतः परिमाणग्रहणम् इति नागेशेन इदानीम् उक्तम्। तस्मात् परिमाणमात्रे प्रथमा इत्यत्र नागेशमते कानि कानि उदाहरणानि द्रोणः खारीयाळकं न तु द्रोणो व्रीहि इति उदाहरणं द्रोणो व्रीहि इत्युदाहरणं नागेशाभिमते नास्ति, केवलं पृथक् पृथक् यथा कृष्णः श्रीज्ञानं तथा तरितरं पृथक् पृथक् लिङ्गाधिक्यस्य उच्चै नीचै स्त्री नपुंसकं पुमान् प्रातिपदिकार्थमात्रे इत्यस्य तथैव द्रोणः खारीयाळकं पृथक् पृथक् उदाहरणं परिमाणमात्रे इत्यस्य इति नागेशस्य हार्दं वर्तते। इदानीं पुनः प्रश्नः आगच्छति। कश्चन मध्ये प्रश्नं करोति, सः कथयति भवद्भिः उक्तं द्रोणशब्देन द्रोणत्वविशिष्टः द्रोणः यथा भाषते तथैव परिमाणत्वेन परिमाणमपि भाषते तच्च परिमाणं लिंगवद्विशेष्यान्वयी द्रोणान्वयी। तर्हि यदि परिमाणत्वेन परिमाणं सर्वत्र द्रोणशब्दात् भाषते तर्हि द्रोणः परिमाणम् इति वाक्ये परिमाणस्य कथनस्य कोपयोगः। द्रोणः इति कथनेन परिमाणबोधो भविष्यति। द्रोणः परिमाणम् इति वाक्ये परिमाणपदोपादानं किमर्थम् इति केषाञ्चित् प्रश्नः आसीत्। भवद्भिः मन्येऽहं सर्वैः अयं प्रश्नः अवगतः। द्रोणः परिमाणम् इति कथनस्य कोपयोगः। यदि द्रोणः कश्चन अन्यः स्यात् तदा वक्तव्यम् अयं परिमाणभूतः द्रोणः न अन्यः आचार्यो वा। किन्तु यदि द्रोणशब्देन द्रोणत्व परिमाणत्वेन परिमाणं सर्वत्र भाषते तर्हि द्रोणशब्दादेव परिमाणस्य बोधः पुनः परिमाणबोधनाय अस्मिन् वाक्ये द्रोणः परिमाणमस्मिन् वाक्ये परिमाणपदोपादानं किमर्थम् इति प्रश्नः। तादृशं प्रश्नं मनसि कृत्य नागेशः उत्तरयति। सः कथयति द्वौ ब्राह्मणौ इतिवत् प्रयोगः। यथा द्वौ ब्राह्मणौ इत्यत्र ब्राह्मणौ इति कथनेन द्वत्वस्य प्रतीतिः भविष्यति। द्वौ इति कथनं निरर्थकम्। द्वौ ब्राह्मणौ इत्यनेन इति वाक्ये द्वौ इत्यस्य उपादानं किमर्थम्? यतो हि ब्राह्मणौ इति द्विवचनेन औविभक्त्या च द्वत्वस्य प्रतीतिः भविष्यत्येव। पुनः द्वत्वप्रतीत्यर्थं द्वौ इति पदस्य उपादानं यथा मनोरञ्जनाय अस्पष्ट प्रतिपादनाय तथैव द्रोणः परिमाणम् इत्यत्रापि परिमाणग्रहणं। यथा द्वौ ब्राह्मणौ इत्यत्र द्वौ ग्रहणं तथा द्रोणः परिमाणम् इत्यत्र परिमाणग्रहणं। द्वौ ब्राह्मणौ इत्यत्र केवलम् अस्पष्टं बोधयितुम् अनुवादयितुञ्च अनुवादकर्तुञ्च
यथा द्वौ इत्यस्य उपादानं तथैव द्रोणेन भासमानस्य परिमाणस्य केवलम अनुवादकरणाय परिमाणपदोपादानम् अन्यत् किमपि तस्य फलं नास्ति। अतएव नागेशभट्टः कथयति द्रोणः परिमाणम् इति इत्येस्तु द्वौ ब्राह्मणौ इतिवत् प्रयोगः। द्रोणः परिमाणम् इत्येषतु द्वौ ब्राह्मणौ इतिवत् प्रयोगः। यथा द्वौ ब्राह्मणौ इति प्रयोगः तथैव द्रोणः परिमाणम् इति प्रयोगः। द्वौ ब्राह्मणौ इत्यत्र द्वौ इत्यस्य यथा उपादानं नोपयुक्तः तथैव द्रोणः परिमाणम् इत्यत्र परिमाणग्रहणं नोपयुक्तं। केवलम् अनुवादयितुम् अस्पष्टं बोधयितुं केवलं एतदर्थमेव परिमाणग्रहणं द्वौ इति पदस्य ग्रहणं वा इति उक्तम्। एवञ्च कदाचित् कश्चित् एवं मध्ये आसीत् कश्चन विद्वान्, तस्य विदुषः शरीरे कण्डूतिः भवति स्म। अतएव वारं वारं सः इतस्ततः पश्यति। सः कथयति यस्य विदुषः शरीरे कण्डूतिः आसीत् सः विद्वान् कथयति, अरे कथं भवान् एवं वदति, द्रोणः परिमाणपदं केवलम् अनुवादबोधनाय अनुवादयितुं परिमाणग्रहणम् अस्पष्टतया बोधयितुं किमपि व्यावर्त्यं तस्य नास्ति। कथं श्रीमद्भिः उक्तं मत्शरीरे तो कण्डूतिः भवति। तदा अध्यापकः कथयति इदानीं वक्तव्यं तस्य व्यावर्त्यं किं। सः कथयति कुत्रचित् कदाचित् मया श्रूयते द्रोणशब्दस्य न केवलं परिमाणमेव अर्थः, द्रोणशब्दस्य काकोप्यर्थः। द्रोणशब्दस्य का अर्थः? काकः, द्रोणाचार्यः। तर्हि यदा द्रोण शब्दस्य काकाद्यर्थः तदा अत्र द्रोणपदेन परिमाणमेव ग्राह्यं न काकादि अर्थः ग्राह्यः, तदर्थं परिमाणग्रहणम् अत्र वाक्ये कृतम् इति अतिरिक्तं फलं किमर्थं तावदागतं द्रोणपरिमाणमिति परिमाणपदं नोपयुक्तम्। उपयुक्तमस्ति काकस्य द्रोणाद् परिमाणातिरिक्तस्य काकाद्यर्थस्य व्यावर्तयितुम् अत्र परिमाणपदम्। अतएव अग्रे कथयति द्रोणशब्दस्य अनेकार्थत्वाद् वा। किन्तु इदानीं चिन्तनीयं, द्रोणशब्दः यदा परिमाणवाची तदैव परिमाणमात्रे इत्यस्य उदाहरणं। यदि द्रोणशब्दः काकवाची तदा लिङ्गाधिक्यस्य उदाहरणं। यथा कृष्णः वासुदेववाची लिंगाधिक्यस्य उदाहरणं, द्रोणः काकः काकमुपस्थापयति काकवाची, द्रोणः कश्चित् पुष्पविशिष्टः आचार्यः तदा लिंगाधिक्यस्य उदाहरणं, परिमाणाधिक्यस्य उदाहरणं नास्ति। अतः परिमाणाधिक्यस्य उदाहरणं तदेव यदा द्रोणशब्दः परिमाणत्वेन परिमाणम् उपस्थापयति। यदि परिमाणत्वेन परिमाणम् उपस्थापयति तदा तत्र परिमाणग्रहणं नावश्यकम्। अतएव वा शब्दस्य उपादानम् आगतम। तर्हि द्रोणशब्दस्य अनेकार्थत्वाद् वा। इदानीं नागेशः परिमाणमात्रे प्रथमा इत्यत्र परिमाणग्रहणसामर्थ्यात् प्रातिपदिकार्थे प्रथमा अंगीकृता, दीक्षितेन परिमाणमात्रे प्रथमा अंगीकृता। तर्हि दीक्षितमतम् इदानीं खण्डयति। मूलोक्तं तु न युक्तं। यथा पूर्वं खण्डितमासीत् नीमांसि निवेशे न मानम्, यतो हि दीक्षितात् पूर्वं केनापि न उक्तम्। अतः आचार्य परंपरा नासीत्, विदुषां परंपरा नासीत्, नीतोपस्थितः प्रातिपदिकार्थः इत्येतस्मिन् विषये। अतः नागेशमते आचार्याणां परंपरा वर्तते, प्रक्रियाकौमुदीकाराणाम् अन्येषां बहूनाम् आचार्याणां परंपरा। यया परंपरया नागेशः स्वीयं मतं तावदुपस्थापयति। दीक्षितमते आचार्य परंपरा नास्ति इति केवलं न मानम् एतस्य इदमेव तात्पर्यमासीत्। इदानीं कथयति मूलोक्तं, मूलग्रंथे सिद्धान्तकौमुद्यां द्रोणोभिः इत्याकारकं यदुदाहरणं दीक्षितेन दत्तं तन्न युक्तं, तन्न समीचीनं, तदुदाहरणं समीचीनं नास्ति। इदानीं खण्डयति। कथं? नागेशः कथयति दीक्षितोक्तं मूलोक्तं दीक्षितोक्तं द्रोणो व्रीहिः परिमाणमात्रे इत्यस्य यदुदाहरणं दीक्षितोक्तं तत् समीचीनं नास्ति, न युक्तं। कथं न युक्तं? अत्र विरोधद्वयम् तैरुक्तम्, अत्र विरोधद्वयं दूषणद्वयं वर्तते। यदि परिमाणमात्रे प्रथमा क्रियते दूषणद्वयम्, एकं दूषणं तिङ् समानाधिकरणे प्रथमा वार्तिकेन सह विरोधः, द्वितीयं दूषणं द्रोणः व्रीहिम् आनयति प्रयोगापत्तिः, द्रोणः व्रीहिम् आनय इति प्रयोगापत्तिः। यथा नीलो घटः
नीलम घटम आने इति प्रयोगो भवति, नीला घटम आने इति प्रयोगो न भवति। कारणं कथम अग्रे अस्माभिः उपस्थापितं। तत्र प्रथमं द्रष्टव्यं दीक्षित मते कथं दोषः। दीक्षित मते तिंग समानाधिकरणे प्रथमा वार्तिक विरोधा परिमाण मात्रे प्रथमा एतस्मिन् ग्रन्थे। यदि द्रोण शब्दात् परिमाण मात्रे प्रथमा क्रियते, द्रोण रूपम जत् परिमाणं तत्परिच्छिन्नो व्रीहीति अर्थः क्रियते, तदा तिंग समानाधिकरणे प्रथमा वार्तिकेन साकं विरोधः। कथं? यथा द्रोणः अस्ति, दीक्षित मते अस्माभिरुच्यते द्रोणः अस्ति, तर्हि द्रोणः अस्ति में दीक्षित मते द्रोण शब्दात् कस्मिन् अर्थे प्रथमा आगता आसीत्? परिमाण मात्रे प्रथमा आगता आसीत्। अस्ति इत्यत्र तिङर्थः कः? कर्ता। तर्हि तिंग सामानाधिकरणे नामो तिंग वाच्यकारक वाचित्वं तिंग सामानाधिकरणे, अर्थात तिंग शब्देन यह अर्थः बोध्यते प्रथमया स एव अर्थः यदि बोध्यते तदा तिंग सामानाधिकरणे। अस्ति इत्यत्र तिंग शब्देन कर्ता बोध्यते, आश्रयः बोध्यते, किंतु द्रोणपदोत्तर प्रथमया परिमाणं बोध्यते, अतः उभयोः तिंगवाच्यकारक वाचित्वं नास्ति। तिंगवाच्यं अस्ति इत्यत्र तिंगवाच्यं कारकं कर्तृकारकं, किंतु प्रथमावाच्यं कर्तृकारकं नास्ति, द्रोणपदोत्तर प्रथमावाच्यं परिमाणं वर्तते। अतः तिंगवाच्यकारक वाचित्व रूप तिंग सामानाधिकरणस्य संभवात् तिंग समानाधिकरणे प्रथमा इति वार्तिकेन साकं दीक्षितस्य महान् विरोधः। अतः दीक्षितोक्तं मूलोक्तं न जुक्तम्। तिंग समानाधिकरणे प्रथमा इति वार्तिकस्य विरोधात् एकं दूषणम्। इदानीं भवन्तः शृण्वन्तु द्वितीयं दूषणं द्रोणो व्रीहिम् आने इति प्रयोगः। भवन्तः इदानीम् अवगच्छन्तु दीक्षितेन अन्वयः कथं कृतः। द्रोणरूपं यत् परिमाणं प्रकृत्यर्थस्य प्रत्यार्थेन साकम् अभेदः, सामान्यविशेषयोरभेदान्वयः, पुनः प्रत्यार्थस्य परिमाणस्य परिच्छेद्य परिच्छेदक भावेन व्रीहि पदार्थे अन्वयः दीक्षितेन अंगीकृतः, अतः तत्परिच्छिन्नो व्रीहि द्रोणो व्रीहि। कारणं शाब्दबोधे किं कारणम् इदानीं द्रष्टव्यम्। अभेद संबंधावच्छिन्न प्रकारता निरूपित विशेषता शाली शाब्दबोध शाब्दबुद्धित्वावच्छिन्नं प्रति समान विभक्तिक पदोपस्थापितानां समान विभक्ति पदोपस्थापितस्य पदार्थस्य उपस्थिति कारणम् एवं भूतः कार्यकारणभावः सर्वत्र अंगीकृतो वर्तते। अभेद संबंधेन शाब्दबुद्धित्वावच्छिन्नं प्रति समान विभक्तिक पदोपस्थिति कारणम्। समान विभक्तिकेन पदेन उपस्थापिता यदि पदार्थः भवति तदैव भेद संबंधेन शाब्दबोधः भवति। समान विभक्तिके द्रोणो व्रीहि इत्यत्र अभेद संबंधेन शाब्दबोधः अस्त्येव नहीं, अत्र तु परिच्छेद परिच्छेदक भावेन शाब्दबोधः। यदि परिच्छेद परिच्छेदक भावेन शाब्दबोधः तदा अयं बोधः भेद संबंधेन शाब्दबुद्धित्वावच्छिन्नं प्रति समान विभक्तिकं कारणं नास्ति। अभेद संबंधेन शाब्दबुद्धित्वावच्छिन्नं प्रति समान विभक्तिकं कारणम्। अतः द्रोणो व्रीहि इत्यत्र भेद संबंधेन परिच्छेद परिच्छेदक भाव संसर्गेण शाब्दबोधः, अतः समान विभक्तिकम् अपेक्षितं नास्ति। यदि समान विभक्तिकम् अपेक्षितं नास्ति तदा विभिन्न विभक्तिकम् अपि वाक्यं भविष्यति। विभिन्न विभक्तिकं वाक्यं द्रोणः इति प्रथमान्तं व्रीहि इति द्वितीयान्तं। द्रोणः व्रीहिम् आने द्वितीयान्तं भविष्यति। समान विभक्तिकं नास्ति। समान विभक्तिकं वाक् पदं कुत्र अपेक्षितं कुत्र कारणम् अभेद संबंधेन शाब्दबोधे। अत्र तु परिच्छेद परिच्छेदक भावेन भेद संबंधेन बोधः दीक्षितेन अभीष्टः स्वीकृतः, अतः तन्मते तत्र समान विभक्तिकम् अपेक्षितं नास्ति। अतः विभिन्न विभक्तिक पद घटितं वाक्यमपि दीक्षित मते भविष्यति। अतः विभिन्न विभक्तिक पद घटितं वाक्यं द्रोणः व्रीहिम् आने इत्यपि वाक्यं दीक्षित मते भविष्यति। इदं वाक्यम् असाधु। द्रोणः व्रीहिम् आने क्वचिदपि लोके लौकिक प्रयोगे लोक व्यवहारे इदं वाक्यं कुत्रचित् नागच्छति। केनापि विदुषा इदं वाक्यं न प्रयुक्तम्। अतः एतस्य वाक्यस्य सर्वथा अभावात् इदं वाक्यं साधु भविष्यति। यतो हि यत्र भेद संबंधेन शाब्दबोधे समान विभक्तिकं भवति, अत्र अभेद संबंधेन शाब्दबोधे समान विभक्तिकं भवति। अत्र भेदेन शाब्दबोधः अत्र समान विभक्तिकं कारणं नास्ति। अतः विभिन्न विभक्तिक पद घटितं वाक्यं दीक्षितमते भविष्यति। अतएव द्रोणो व्रीहिमाने इति वाक्यस्य प्रयोगापत्तिः। अतः परिमाणमात्रे प्रथमा इति नाङ्गीकार्यम्। तस्मात् नागेशभट्टेन अद्य केवलं परिमाणग्रहणस्य यदुदाहरणं दीक्षितेन दत्तं तस्य खण्डनं कृतम्। एवं नियमांश नीतोपस्थित प्रातिपदिकार्था इति निवेशे किमपि प्रमाणं नास्ति। प्राचीनाचार्याणां किमपि कापि परंपरा नास्ति। एतत् सर्वम् अङ्गीकृत्य खण्डनं कृतम्। अग्रे
नीतोपस्थितः प्रातिपदिकार्थस्यापि तत्र खण्डने अनेकानि बहूनि दूषणानि नागेशभट्टः बहुदूषणं तावत् नागेशभट्टः तावत् प्रदास्यति। अतः अग्रे विचारः पुनः भविष्यति। अहम् अत्रैव स्वीयं विचारं समापयामि। एवञ्च नमस्काराः, धन्यवादाः, सर्वान् नमस्करोमि। धन्यवादाः।